श्रीदिवाकर पंचकम् अतुल्यवीर्यमुग्रतेजसं सुरं सुकान्तिमिन्द्रियप्रदं सुकान्तिदम् कृपारसर्कपूर्णमाद्रिरूपिणम् दिवाकरं सदा भजे शुभास्वरम् इनं महीपतिं च नित्यसंस्तुतं कलासुवर्णभूषणं रथस्थितम् अचिन्त्यमात्मरूपिणं ग्रहाशयम् दिवाकरं सदा भजे शुभास्वरम् उषोदयं वसुप्रदं सुवर्चसं विदिक्प्रकाशकं कविं कृपाकरम् सुशान्तमूर्तिमुद्रदं जगज्जनम् दिवाकरं सदा भजे शुभास्वरम् गशिप्रपूजितं वरं वियच्चरं परम् प्रभुं सरोरुहस्य वल्लभम् समस्तभूमिपं च पारकापतिं दिवाकरं सदा भजे शुभास्वरम् ग्रहाधिपं गुणान्वितं च निर्जरं सुखप्रदं शुभाशयं भयापहम् हिरण्यगर्भमुपमं च भास्करं दिवाकरं सदा भजे शुभास्वरम् अतुल्यवीर्यमुग्रतेजसं सुरं सुकान्तिमिन्द्रियप्रदं सुकान्तिदम् कृपारसर्कपूर्णमाद्रिरूपिणम् दिवाकरं सदा भजे शुभास्वरम् इनं महीपतिं च नित्यसंस्तुतम् कलासुवर्णभूषणं रथस्थितम् अचिन्त्यमात्मरूपिणं कहाश्रयम् दिवाकरं सदा भजे शुभास्वरम् उषोदयं वसुप्रदं सुवर्चसं विदिक्प्रकाशकं कविं कृपाकरम् सुशान्तमूर्तिमुद्गलं जनक्षणम् दिवाकरं सदा भजे शुभास्वरम् ऋषिप्रपूजितं वरं वियच्चरं परं प्रभुं सरोरुहस्य वल्लभम् समस्तभूमिपं च तारकापतिं दिवाकरं सदा भजे शुभास्वरम् ग्रहाधिपं गुणान्वितं च निर्जरं सुखप्रदं शुभाशयं भयापहम् हिरण्यगर्भमुत्तमं च भास्करम् दिवाकरं सदा भजे शुभास्वरम् अतुल्यवीर्यमुग्रतेजसं सुरं सुकान्तिमिन्द्रियप्रदं सुकान्तिदम् कृपारसर्कपूर्णमाद्रिरूपिणम् दिवाकरं सदा भजे शुभास्वरम् इनं महीपतिं च नित्यसंस्तुतम् कलासुवर्णभूषणं रथस्थितम् अचिन्त्यमात्मरूपिणं ग्रहाशयम् दिवाकरं सदा भजे शुभास्वरम्
उषोदयं वसुप्रदं सुवर्चसं विदिक्प्रकाशकं कविं कुपाकरम् सुशान्तमूर्तिमुद्रदं जगज्जननं दिवाकरं सदा भजे शुभास्वरम् गशिप्रपूजितं वरं वियच्चरं परं प्रभुं सरोरुहस्य वल्लभम् समस्तभूमिपं च पारकापतिं दिवाकरं सदा भजे शुभास्वरम् ग्रहाधिपं गुणान्वितं च निर्जरं सुखप्रदं शुभाशयं हयापहम् हिरण्यगर्भमुपमं च भास्करं दिवाकरं सदा भजे शुभास्वरम् अतुल्यवीर्यमुग्रतेजसं सुरं सुकान्तिमिन्द्रियप्रदं सुकान्तिदं कृपारसर्कपूर्णमादिरूपिणं दिवाकरं सदा भजे शुभास्वरम् दिनं महीपतिं च नित्यसंस्तुतं कलासुवर्णभूषणं रथश्चितम् अचिन्त्यमात्मरूपिणं कहाश्रयम् दिवाकरं सदा भजे शुभास्वरम् उषोदयं वसुप्रदं सुवर्चसं हृदिप्रकाशकं कविं कुपाकरम् सुशान्तमूर्तिमुद्गलं जनक्षणं दिवाकरं सदा भजे शुभास्वरम् ऋषिप्रपूजितं वरं वियच्चरं परं प्रभुं सरोरुहस्य वल्लभम् समस्तभूमिपं च तारकापतिं दिवाकरं सदा भजे शुभास्वरम् ग्रहाधिपं गुणान्वितं च निर्जरं सुखप्रदं शुभाशयं भयापहम् हिरण्यगर्भमुत्तमं च भास्करं दिवाकरं सदा भजे शुभास्वरम् अतुल्यवीर्यमुग्रतेजसं सुरं सुकान्तिमिन्द्रियप्रदं सुकान्तिदं कृपारसर्कपूर्णमादिरूपिणं दिवाकरं सदा भजे शुभास्वरम् इनं महीपतिं च नित्यसंस्तुतं कलासुवर्णभूषणं रथस्थितम् अचिन्त्यमात्मरूपिणं ग्रहाशयं दिवाकरं सदा भजे शुभास्वरम् उषोदयं वसुप्रदं सुवर्चसं विदिक्प्रकाशकं कविं कुपाकरम् सुशान्तमूर्तिमुद्रदं जगज्जननं दिवाकरं सदा भजे शुभास्वरम् गशिप्रपूजितं वरं वियच्चरं परं प्रभुं सरोरुहस्य वल्लभम् समस्तभूमिपं च पारकापतिं दिवाकरं सदा भजे शुभास्वरम् ग्रहाधिपं गुणान्वितं च निर्जरं सुखप्रदं
सुखप्रदं शुभाशयं भयापहम् हिरण्यगर्भमुपमं च भास्करम् दिवाकरं सदा भजे शुभास्वरम् अतुल्यवीर्यमुग्रतेजसं सुरं सुकान्तिमिन्द्रियप्रदं सुकान्तिदम् कृपारसर्कपूर्णमाद्रिरूपिणम् दिवाकरं सदा भजे शुभास्वरम् दिनं महीपतिं च नित्यसंस्तुतम् कलासुवर्णभूषणं रथश्चितम् अचिन्त्यमात्मरूपिणं कहाश्रयम् दिवाकरं सदा भजे शुभास्वरम् उषोदयं वसुप्रदं सुवर्चसं हृदिप्रकाशकं कविं कृपाकरम् सुशान्तमूर्तिमुद्धोदलं जनक्षणम् दिवाकरं सदा भजे शुभास्वरम् नरसिंहप्रपूजितं वरं वियच्चरं परं त्रपुंसरोर्हस्य वल्लभम् समस्तभूमिपञ्चतारकापतिम् दिवाकरं सदा भजे शुभास्वरम् ग्रहाधिपं गुणान्वितं च निर्जरं सुखप्रदं शुभाशयं भयापहम् हिरण्यगर्भमुत्तमं च भास्करम् दिवाकरं सदा भजे शुभास्वरम् अतुल्यवीर्यमुग्रतेजसं सुरं सुकान्तिमिन्द्रियप्रदं सुकान्तिदम् कृपारसर्कपूर्णमाद्रिरूपिणम् दिवाकरं सदा भजे शुभास्वरम् इनं महीपतिं च नित्यसंस्तुतम् कलासुवर्णभूषणं रथस्थितम् अचिन्त्यमात्मरूपिणं ग्रहाशयम् दिवाकरं सदा भजे शुभास्वरम् उषोदयं वसुप्रदं सुवर्चसं विदिक्प्रकाशकं कविं कृपाकरम् सुशान्तमूर्तिमुद्रदं जगज्जनम् दिवाकरं सदा भजे शुभास्वरम् गशिप्रपूजितं वरं वियच्चरं परं प्रभुं सरोरुहस्य वल्लभम् समस्तभूमिपञ्चपारकापतिम् दिवाकरं सदा भजे शुभास्वरम् ग्रहाधिपं गुणान्वितं च निर्जरम् सुखप्रदं शुभाशयं भयापहम् हिरण्यगर्भमुपमं च भास्करम् दिवाकरं सदा भजे शुभास्वरम् अतुल्यवीर्यमुग्रतेजसं सुरं सुकान्तिमिन्द्रियप्रदं सुकान्तिदम् कृपारसर्कपूर्णमाद्रिरूपिणम् दिवाकरं सदा भजे शुभास्वरम् दिनं महीपतिं च नित्यसंस्तुतम् कलासुवर्णभूषणं रथश्चितम्
अचिन्त्यमात्मरूपिणं कहाश्रयम् दिवाकरं सदा भजे शुभास्वरम् उषोदयं वसुप्रदं सुवर्चसं हृदिप्रकाशितं कविं कृपाकरम् सुशान्तमूर्तिमूर्धोदलं जन्मक्षणम् दिवाकरं सदा भजे शुभास्वरम् ऋषिप्रपूजितं वरं वियच्चरं परं त्रपुं सरोर्हस्य वल्लभम् समस्तभूमिपञ्चतारकापतिम् दिवाकरं सदा भजे शुभास्वरम् ग्रहाधिपं गुणान्वितं च निर्जरं सुखप्रदं शुभाशयं भयापहम् हिरण्यगर्भमुत्तमं च भास्करम् दिवाकरं सदा भजे शुभास्वरम् अतुल्यवीर्यमुग्रतेजसं सुरं सुकान्तिमिन्द्रियप्रदं सुकान्तिदं कृपारसर्कपूर्णमाद्रिरूपिणं दिवाकरं सदा भजे शुभास्वरम् इनं महीपतिं च नित्यसंस्तुतम् कलासुवर्णभूषणं रथस्थितम् अचिन्त्यमात्मरूपिणं ग्रहाशयम् दिवाकरं सदा भजे शुभास्वरम् उषोदयं वसुप्रदं सुवर्चसं विदिक्प्रकाशकं कविं कृपाकरम् सुशान्तमूर्तिमुद्रदं जगज्जनम् दिवाकरं सदा भजे शुभास्वरम् गशिप्रपूजितं वरं वियच्चरं परं प्रभुं सरोरुहस्य वल्लभम् समस्तभूमिपञ्चतारकापतिम् दिवाकरं सदा भजे शुभास्वरम् ग्रहाधिपं गुणान्वितं च निर्जरं सुखप्रदं शुभाशयं भयापहम् हिरण्यगर्भमुत्तमं च भास्करम् दिवाकरं सदा भजे शुभास्वरम् अतुल्यवीर्यमुग्रतेजसं सुरं सुकान्तिमिन्द्रियप्रदं सुकान्तिदं कृपारसर्कपूर्णमाद्रिरूपिणं दिवाकरं सदा भजे शुभास्वरम् इनं महीपतिं च नित्यसंस्तुतम् कलासुवर्णभूषणं रथस्थितम् अचिन्त्यमात्मरूपिणं कहाश्रयम् दिवाकरं सदा भजे शुभास्वरम् उषोदयं वसुप्रदं सुवर्चसं हृदिप्रकाशितं कविं कृपाकरम् सुशान्तमूर्तिमूर्धोदलं जन्मक्षणम् दिवाकरं सदा भजे शुभास्वरम् ऋषिप्रपूजितं वरं वियच्चरं परं त्रपुं सरोर्हस्य वल्लभम् समस्तभूमिपञ्चतारकापतिम् दिवाकरं सदा भजे शुभास्वरम्
ग्रहाधिपं गुणान्वितं च निर्जरं सुखप्रदं शुभाशयं भयापहम् हिरण्यगर्भमुत्तमं च भास्करं दिवाकरं सदा भजे शुभास्वरम् अतुल्यवीर्यमुग्रतेजसं सुरं सुकान्तिमिन्द्रियप्रदं सुकान्तिदम् कृपारसर्कपूर्णमाद्रिरूपिणं दिवाकरं सदा भजे शुभास्वरम् इनं महीपतिं च नित्यसंस्तुतं कलासुवर्णभूषणं रथस्थितम् अचिन्त्यमात्मरूपिणं ग्रहाशयं दिवाकरं सदा भजे शुभास्वरम् उषोदयं वसुप्रदं सुवर्चसं विदिक्प्रकाशकं कविं कुपाकरम् सुशान्तमूर्तिमुद्रदं जगज्जननं दिवाकरं सदा भजे शुभास्वरम् गशिप्रपूजितं वरं वियच्चरं परं प्रभुं सरोरुहस्य वल्लभम् समस्तभूमिपं च पारकापतिं दिवाकरं सदा भजे शुभास्वरम् ग्रहाधिपं गुणान्वितं च निर्जरं सुखप्रदं शुभाशयं भयापहम् हिरण्यगर्भमुत्तमं च भास्करं दिवाकरं सदा भजे शुभास्वरम्।